ओं गणानां त्वा गणपतिं हवामहे कविं कवीनावोमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनाम वित्रियवतु महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। विष्णु आदित्य गणपति अंबिका समेत श्री उमा महेश्वर स्वामी देवता प्रीत्यर्थम महान्यास पारायणं करिष्ये। ओम अथात पंचांग रुद्राणाम ओंकार मंत्र संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ओम भूर्भुवस्वः ओं नमस्ते रुद्रमन्योतो देशवे नमः। नमस्ते स्तुतत्मने बाहुभ्यामुदते नमः। या दैशस्यवतमा शिवं बभूवते तनुः शिवाचरव्याया तौतयादो रुद्रमुडया। ओम कं कं गं गं आं ओं नमो भगवते रुद्राय नम ओं पूर्वांगरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरमं देवकाराय नमो नमः। ओं भूर्भुवस्वः ओं निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः। हिरण्याय नमः हिरण्यलिंगाय नमः। सुवर्णाय नमः सुवर्णलिंगाय नमः। दिव्याय नमः दिव्यलिंगाय नमः। भवाय नमः भवलिंगाय नमः। शर्वाय नमः शर्वलिंगाय नमः। आत्माय नमः आत्मलिंगाय नमः। परमाय नमः परमलिंगाय नमः। एतस्सोमस्य सूर्यस्य सर्वलिंगगुस्थापयति पाणिमन्तं पवित्रं ओं जिं चिञ्जन्यन्यो जीं ओं नमो भूतेन्द्राय मं ओं दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ओं भूर्भुवस्वः ओं सिं अपैति मृत्युरमृतं न आगन्वैवस्वतो न अभजं कृणोतु पर्णं वनस्पतिरिवाभिनस्ति रयस्य जतान्नस्य चेपतिः। ओं वुं टं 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 टन्नं वुं ओं नमो भूतेन्द्राय सिं ओं पश्चिमाङ्गरुद्राय नमः। वाहन वृषभो यस्य वासुकी कंठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। ओं भूर्भुवस्वः ओं वां प्राणानां विशान्तकः तेन अन्नेनाप्यायस्व। नमो रुद्राय विष्णवे मुख्यं मे पाहि। ओं यें तं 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 धन्नं ऐं ओं नमो भगवते रुद्राय वां ओं उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ओं भूर्भुवस्वः ओं युं यो रुद्राग्नो यो अप्सुवोषधीषु यो रुद्रो विश्वा भुवना निवेश तस्मै रुद्राय नमोऽस्तु। ओं पं पं भं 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 औं ओं नमो भूतेन्द्राय यं ओं ऊर्ध्वाङ्गरुद्राय नमः। नमस्ते निधनापयतु प्राणानां यो रुद्रपञ्च तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्निजगत्प्रदीप्तकनकप्रस्पर्धितेजो वयं गम्भीरध्वनिधामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुज्जितलोलपिङ्गलजटाभारप्रबद्धोरकं वन्दे सिद्धसुरासुरेन्द्रनिमितं पूर्वमुखं सूरिनः। ओं कं खं गं आं ओं नमो भूतेन्द्राय नम ओं पूर्वमुखाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः। कालाभ्रप्रपनाञ्जनज्जितमं व्यावृत्तपिङ्गेक्षणं कर्णोद्भाषितभोग्यमस्तगमनिभोग्यनतं श्लाङ्कुरं सर्पप्रोक्तकपालसिद्धिशकलव्याकेन सच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरुद्रं मुखम्। ओं इं चञ्चञ्जन्यं ईं ओं नमो भगवतेन्द्राय ओं दक्षिणमुखाय नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। प्रालेयाचलमिन्दकुन्दधवणङ्गो क्षीरपेन प्रभं भस्माभिषक्तमनङ्गदेहदानज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणे
स्तुतिपतेरभ्यक्तितं योगिभिर्वं देहं सकलं कलङ्करितं स्थानोर्मुखं पश्चिमं ॐ वुं टन् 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 ॐ ॐ नमो बोधिद्राय शिं ॐ पश्चिममुखाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः जोरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्तनं भ्रूविक्षेपकटाक्षवीक्षणरः संसक्तकर्णोद्भवं स्निग्धं बिम्बफलाधरम् परहितन्नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलं वक्त्रं हरश्चोत्तरम् ॐ यें तं तन्नो ऐं ॐ नमो बोधिद्राय वां ॐ उत्तरामुखाय नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवों व्यक्ताव्यक्तगुणेतरं वरदं क्षत्रिंशतत्वात्तं तस्मादुत्तमतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रं तजर्गुं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चमीश्वरस्य वदनम् खव्यापितेजोभयं ॐ ॐ पं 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 ॐ ॐ नवोदिद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पादो दक्षिणे पादु शङ्करः पश्चिमे पादु विश्वेशो नीलकण्ठः ततोत्तरे ईशान्यां पादु मे दर्वो आग्नेयां पार्वतीपतिः नैऋत्यां पादु मे रुद्रो वायुयां नीललोहितः ऊर्ध्वे जलोचनः पादु अधरायां महेश्वरः एताभ्यो दशेभ्यो सर्वतः पादु शङ्करः नारुद्रो रुद्रमर्चयेतो न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः याते रुद्रशपातनोरघोरा पापकालिनी दयानस्तनवासन्तमया गिरिशन्तापिचाकसीः शिकायै नमः तेषां सहस्रयोजने वदन्वादन्वसि शिरसे नमः सहस्राणसहस्रतो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वदन्वादन्वसि ललाटाय नमः हपुंसस्तु जिषत्वसरन्तरिक्षसद्धोता वेदिषा दधिचतुरो नशतनृषत्वरसद्भ्यो मसदभ्या गोजा अर्धजा त्रिजा अर्धं बृहत् भुवोर्मध्याय नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्मे वन्दनान् मुक्षोर्मुक्षीयमामृतात् नेत्राभ्या नमः नमः श्रुत्याय पत्याय नमः काट्याय नीत्याय नमः सूज्याय रस्याय नमो नाद्याय वैशन्ताय च कर्णाभ्या नमः मानस्तोकेतन येमान आयुष्मानो गोषमानो अश्वेषु नीरिषः वीरान्मानो द्रवामितोपधीरविष्णुं तनपसा विदेमते नासिकायै नमः अवदत्यदनुत्वं सहस्राक्षसदेषु दे निशीलशैल्यानमुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवाश्रिकण्ठाः सर्वा अदक्षमाचराः तेषां सहस्रयोजने वधन्वादन्वसि कण्ठाय नमः नीलग्रीवाश्रिकण्ठादिवगं रुद्रा उपश्रिताः तेषां सहस्रयोजने वधन्वादन्वसि उपकण्ठाय नमः नमस्ते स्वायुधायानाथाय दुष्णवे उभाभ्यां तदे नमो बाहुभ्यां तव तन्मने बाहुभ्यां नमः याते हेतन्मीडुष्टम हस्ते बभूव देदनुः तयास्मान् विश्वदत्तमयक्मया परिभुजा ओ बाहुभ्यां नमः ये तीर्थानि पर्यन्तु सुखावन्तो निषङ्गिणः तेषां सहस्रयोजने धन्वानदन्वसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्त्वमां भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रवधनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः तज्जनेभ्यः नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेस्तु रुद्ररूपेभ्यः मध्यमाभ्यः नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नोर्धप्रचोदयात् अनामिकाभ्यः नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे सदा शिवं कनिष्ठिकाभ्यः नमः नमो वक्रिकेभ्यो देवानागमुदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमारहतेभ्यो नमामि वत्केभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विष्णुरूपेभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षद्भ्योर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः पार्श्वाभ्यां नमः विद्यन्दनकभजन विसर्यो बाणवाग्मुता अनेशन्नस्तेषव आपुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भद्मभद्दताग्रे भूतस्य जातपदरेक आसीत् सदा दारपृथिवीन्द्यामुदे मां कस्मै देवाय विषा विदेम
नाभ्ये नमः मीषुष्टमशिवतमशिवो न सुमना भव परमे वृक्षाय निधाय कुटिम्बतान आचरपिनाग्निभ्रतागिः कट्ये नमः ये भूतानामधिपतयाभिषेका सत्यवर्धिनः तेषां सहस्रयोजने वधन्वान् निर्मसि गुक्ष्याय नमः येन्नेषु विज्यन्ते पात्रेषु भूतो जनानो ये पथाम्पति रक्षैलभुता युविदः तेषां सहस्रयोजने वधन्वान् निर्मसि अंडाभ्य नमः सशिराजातवेदाः क्षरं परमं पदं वेदानाग्निशिरमुत्तमम् जातवेदशेषस्य माता ब्रह्मभूर्भुवद्वरोम् अपानाय नमः अपोभत्पृश्य मानो महान्तमुतमानात्मकं मानमुक्षन्तमुतमानमुक्षितुम् मानवधे पितरं मोदमातरं प्रियामानस्तनुवः ऊरुभ्यः नमः एषतीर्द्रभागस्तञ्जिषस्पतेनावसेन पदो मूजपदो दीक्ष्यतन्वापिनाकहस्तः कृत्तिवासाः जानुभ्यां नमः सकुंसिष्ठजित्समपावौ सिद्ध्योद्बुदन्वा प्रलीता विरहस्ता बृहत्पते प्रदीयारतेन रक्षोः मित्राग्मवबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोक्षेषु रुद्रस्तस्मै रुद्राय नमोऽस्तु गुल्पाभ्यां नमः ये पथाम्पति रक्षैलवृदा युविदः तेषां सहस्रयोजने वदन्वा निर्मसि पादाभ्यां नमः अद्य वदद्भक्ता प्रथमो देव्योऽभिषको ऐकुश्च सर्वाञ्जम्भयन् सर्वास्ते धान्यः कवचाय नमः नमो बिल्वनेति कवचनेति नमः श्रुताय च सुसेनाय च उपकवचाय नमः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानहं तेभ्यो कर्णमः तृतीय नेत्राय नमः प्रमुञ्च धन्वनस्त्वा उभयोरात्रियोज्यां याश्च ते हस्तैषवः पराता भगवोप हस्त्राय भटो एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वा धन्वानदन्वसि शिरसे नमः सहस्राणि सहस्रतो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वधन्वान् निर्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारण्यसेत् ॐ मूर्ध्ने नमः नं नासिकाय नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः ॐ हृदयाय नमः तेन दक्षिणहस्ताय नमः रुं वामहस्ताय नमः त्रान्नाभ्ये नमः यं पादाभ्यां नमः सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भवत्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रपदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः पूर्वमध्यमाभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः हृदयाय नमः सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे सदा शिवो मूर्ते नमः अस्य श्रियं गायत्री स्तोत्र महामन्त्रश्च आत्मा ऋषिः परमात्मा देवता व्यक्त गायत्री छन्दः हंस गायत्री प्रसादिज्यते हंस गायत्री जपे विनियोगः हंसामङ्गुष्ठाभ्यां हंसीं दतिनीभ्यां हंसो मध्यमाभ्यां हंसेमनाभ्यां हंसो कनिष्ठिकाभ्यां हंसः करलकपुष्टाभ्यां हंसामृतयाय हंसीं सरसे हंसुं शिकाये वषटो हंसे कवचाय हंसो नेत्रत्रयाय बहुषटो हंसात्राय भटो भूर्भुवत्पुरामिति दिग्बन्धः ध्यानं गमागमस्तङ्गगनादिशून्यं चिद्रोपदीपं दिविरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालय प्रोक्तो जीवो देवस्तनातनः यदि यज्ञानिर्मायं सोऽहं भावेन पूजयेतु हंसो हंस परमहंसस्सोऽहं हंसस्सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेतयो ब्रूयात् हंसो नाम सदाशिवः एव ज्ञानविधिं कृत्वा ततस्तं पुनमारभेत् इन्द्रादीन् दिक्षुभिन्यश्च ॐ मूर्भुवस्वः ॐ त्राता रवीन्द्रमविता रवीन्द्रगुं हुवे हुवे सुभगुंसो रवीन्द्रं हुवेन शक्रं पुरुहूतमिन्द्रगुस्वत्तिनो भगवाधात्मिन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ मूर्भुवस्वः ॐ नं तन्नो देवनस्य विद्वान् देवस्य हेडोवयासयिष्टाः यजिष्ठोपरितमस्वरुजान विश्वाद्वेषाग्मसि प्रमुज्यस्मदो ॐ नमो भगवते रुद्राय नं आग्नेय दिग्भागे अग्नये नमः ॐ मूर्भुवस्वः ॐ सुगन्धपन्तां भुजं गुणोद यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेन व्यषिञ्चन्त देवाः
तदस्य चित्रमहविषायाम ओं नमो भूतेन्द्राय ओं ओं दक्षिणदिग्भागे यमाय नमः ओं भूर्भुवस्वः ओं भुं असंवन्तमे यमानमित्यस्तेनस्तेत्यां तस्करस्यान्वेषे अन्यमत्पदि च साधयित्या नमो देवनुतेतुभ्यमस्तु ओं नमो भवदेरुद्राय भौं ओं निरुदिग्भागे निरुतये नमः ओं भूर्भुवस्वः ओं गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेडमानवरुणेह भोज्यसिंहसमानाय प्रमोषीः ओं नमो भूतेन्द्राय गं ओं पश्चिमदिग्भागे वरुणाय नमः ओं भूर्भुवस्वः ओं वं आनानियद्भिस्सजनीवरद्भरं शास्यनीभिर्वयाः यज्ञं वायोऽस्मिन् विषमादिष्टयूयं पादस्वस्तिभिस्तदानः ओं नमो भूतेन्द्राय ओं वं वायुदिग्भागे वायवे नमः ओं भूर्भुवस्वः ओं तें वैपुंसामं व्रतेत वमनस्तनोषबिभ्रतः प्रजावन्तोऽसि मे इन्द्राणी देवी सुभगा सुपत्नी ओं नमो भूतेन्द्राय तें ओं उत्तरदिग्भागे कुबेराय नमः ओं भूर्भुवस्वः ओं ऋं तमीशानं जगतस्तस्तुषस्पतिं धियं जन्मवसे उमे भयं पूषानो यथा वेदसा मसत्प्रजे रक्षिता पायरदब्धस्वस्तये ओं नमो भूतेन्द्राय ऋं ओं ईशानदिग्भागे ईश्वराय नमः ओं भूर्भुवस्वः ओं द्राम् अस्मे रुद्रा मेहना पर्वतासो पुत्रः चेवरहूतो सुजोषाः यस्य विशदेस्तु पदेदायि पचिन्द्रज्येष्ठा अस्मानमुन्तु देवाः ओं नमो देद्राय द्रां ओं ऊर्ध्वदिग्भागे आकाशाय नमः ओं भूर्भुवस्वः ओं युं शोणापतिभुवानुक्षणा निवेशने यच्छानसर्वसप्रदाः ओं नमो भूतेन्द्राय यं ओं अधोदिग्भागे पृथिव्यै नमः आदौ प्रणमुच्चार्य व्याहुतिप्रणवन्तदा बीजमन्त्रं समुच्चार्य मन्त्रान्ते बीजमुच्चरेत् ललाटनेत्रकर्णेषु मुखे बाह्वोश्यनासिके जठरेणापि मूर्धोश्चापादयोर्दशदैहिकं बीजमन्त्रं समुच्चार्य मन्त्रान्ते बीजमुच्चरेत् ओं भूर्भुवस्वः ओं ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च त्रातारमिन्द्रमितारमिन्द्रं हुवे हवे शवंसोरमिन्द्रं हुवेन शक्रमुरुहोतमिन्द्रं दुःसत्यनामकवाधात्मिन्द्रः ओ नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओं नमो भवदेन्द्राय ओं ओं पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ओं भूर्भुवस्वः ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च तन्नोऽग्निर्वरुणस्य विद्वान् देवस्य हेडोवयासीष्टाः यजिष्ठावृतमस्तु विचारं विश्वाद्वेषां शिप्रमुज्यस्पदवो नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओं नमो भगवते रुद्राय नमो आग्नेयदिग्भागे नेत्रयोस्ताने अग्रये नमः ओं भूर्भुवस्वः ओं ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च सुकन्नप्पन्तापभयं गुणोदयस्मिन्नक्षत्रयमये च राजः यस्मिन्नेन भ्यङ्गन्देवाः तदस्य चित्रमविषायाम वो नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो भूतेन्द्राय ओं ओं दक्षिणदिग्भागे कर्णयोस्ताने यमाय नमः ओं भूर्भुवस्वः ओं भुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च संवन्तमे च मानमित्यस्तेनस्तेत्यां तस्करस्यान्वेषे अन्यमत्वं च साधयित्या नमो देवनुतेतुभ्यमस्तु वो नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो भगवते रुद्राय भं ओं निरुदिग्भागे मुखस्थाने निरुतये नमः ओं भूर्भुवस्वः ओं गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेडमानवरुणेह भोज्यसिंहसमानाय प्रमोषीः ओ नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो भगवते रुद्राय गं ओं पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ओं भूर्भुवस्वः ओं ओं नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च आनानयद्भिस्सजनेभिरध्वरगं सहस्रिणीभिर्वयाः यज्ञं वायो अस्मिन् अभिषमादेष्वयूयं पात स्वस्तिभिस्तदानः वो नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो भवदेन्द्राय ओं ओं वायुदिग्भागे नासिकास्थाने वायवे नमः ओं भूर्भुवस्वः ओं तें नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वयं सोमं व्रतेत पवनस्तनोषो
बिभ्रतः प्रजापन्तोऽसि महेन्द्राणि देवी सुभगा सुपत्नी वो नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो उदयद्राय ते ओम उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ओम भूर्भुवस्वा ओम रुं नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च तमीशानं जगतस्तस्तु षट्पदिं दियञ्जन्ममुसे उमहे वयं पूषाण यथा वेदसामसत्भृते रक्षिता पायरदब्धस्वतये वो नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च वो नमो भवदेन्द्राय ओम ईशानदिग्भागे नाभिस्थाने ईश्वराय नमः ओम भूर्भुवस्वा ओम द्रां नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च अस्मे रुद्रामिह नापर्वतासो पुत्रहत्ये परहूतो सुजोषाः यस्यं शतेस्तवदेदाय पचीन्द्रज्येष्ठात्मानमन्तु देवाः वो नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम नमो भगवते रुद्राय द्रां ओम ऊर्ध्वदिग्भागे मूर्धिस्थाने आकाशाय नमः ओम भूर्भुवस्वः ओम यं नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च शोणाद्रिभुवानुक्रीडान्वेषणे यच्छानसर्वसप्रदाः ओ नमः शम्भवे च मयो भवे नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम नमो भवदेन्द्राय यं ओम अधोदिग्भागे पादयोस्थाने पृथिव्यै नमः व्याहुति प्रणवं बीजं शम्भवे च ततः परं दिग्मन्त्रं शम्भवे चान्तं बीजं प्रणवमुच्चरेत् शिखाशिरश्च मूर्धा च ललाटं नेत्रकन्नको मुखं च कण्ठबाहू च हृन्नाभीजकटिस्तदा ऊरू जानो जङ्गपादौ षोडशाङ्गस्थलानि वै ओं भूर्भुवस्वः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च विभूरसि प्रवाह नरौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः ओम नमो भवदेन्द्राय आं ओम शिखास्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम आं वनरिधव्यवानो रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमोदेन्द्राय आं ओम शिरस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम जिं स्वात्रोऽधिप्रजेता रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय जीं ओम मूर्धिस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च तुतो शिप्तवेदा रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय जीं ओम ललाटस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम मुषिकजगवे रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय ओम नेत्रयोस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम अंगारसिबंभारे रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय ओम कर्णयोस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय नमः शिवाय शिवतराय च ओम रुं अवसनितवस्वान् रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय रुं ओम मुखस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम रूं सिन्दूरषमाज्जालीय रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय रूं ओम कंठयोस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम लुं सम्रार्षिकुशानो रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय लुं ओम बाह्वोस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम लुं परिषद्योधिभौमानो रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय लुं ओम हृदयस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम यें पृथक्वादिनवस्वान् रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय यें वो नाभिस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम ऐं असमृष्टो दैव्यसूतो रौद्रेणानीकेन पाहि माग्ने विप्रुहि मामामायिगुंसीः वो नमो भवदेन्द्राय ऐं ओम कटिस्थाने रुद्राय नमः ओम भूर्भुवस्वः नमः शम्भवे च मयो भवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च ओम
अर्थधामासुपज्योतिरौद्रेणानीकेन पाहिमाग्निविप्लहे मामामांसि ओं नमो भगवते रुद्राय ओं ओं ऊरु मध्यस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः भवेत् नमः शंकराय महेश्वराय नमः शिवाय शिवराज ओं ओं ब्रह्मज्योतिरसुपर्धामारौद्रेणानीकेन पाहिमाग्निविप्लहे मामामांसि ओं नमो भगवते रुद्राय ओं जानुस्थाने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः भवेत् नमः शंकराय महेश्वराय नमः शिवाय शिवराज ओं अजोस्य कपाद्रौद्रेणानीकेन पाहिमाग्निविप्लहे मामामांसि ओं नमो भगवते रुद्राय ओं जंगयोस्ताने रुद्राय नमः ओं भूर्भुवस्वः नमः शम्भवे नमः भवेत् नमः शंकराय महेश्वराय नमः शिवाय शिवराज ओं ऐरसि पुत्रे रौद्रेणानीकेन पाहिमाग्निविप्लहे मामामांसि ओं नमो भगवते रुद्राय ओं पादयोस्ताने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेषु अपराजितो भवति ततो भूतप्रेतपिशाचबद्ध ब्रह्मराक्षस यक्षयमदूत शाकिनी ठाकिनी सर्पस्वापद शत्रुतस्कर ज्वराः उपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानकं रक्षन्तु मनोज्योतिर्जहतामाज्यं विच्छिन्नं यज्ञकं समिमं दधातु बृहस्पतिस्तुनुतामिमन्नो विश्वे देवाय हमादयन्तां कुक्ष्याय नमः अभोज्यज्ञस्तमिदाजनानामृतजेनुवायति मुषादं यक्वाय प्रभया मुज्यः नाप्रभानवतिष्ठते नाकमज्जानाभ्ये नमः अग्निर्मूर्धादिवक्रोत्पदे पृथिव्याय पाग्रेताग्निर्मते हृदयाय नमः मूर्धानन्दिवोरतिं पृथिव्या वैश्वानर मुदाय जातमग्निं कविं सम्भ्राम्यञ्जनानामासन्नापात्रं जनेन्त देवाः कण्ठाय नमः बर्बाणि देवर्मभिच्चादयामि सोमस्वाराजावृते नाभिभक्तां वरोर्वरीयो वरिवस्ते स्तुजेन्दन्त्वानुमन्तु देवाः मुखाय नमः जातवेदा इति वा पावकोऽसि वैश्वानरो इति वा वैद्युतोऽसेजं प्रजाभ्यो यजमानाय लोकं पूज्यं पुष्टिं तदब्जा उत्स्वासरसे नमः ब्रह्मात्मनुपदसुतदातकामयता समात्मना पज्येयेति आत्मन्नात्मन्नित्यां त्रयिता तस्मै दशमग्मुहूतप्रत्यक्षुरो सदशहूतो भवतु दशहूतो वै नामैधातं वा एतं दशहूतकं सन्दं दशहूतेत्यादक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मनित्यां त्रयिता तस्मै सप्तममुहूतप्रत्यक्षुणोत् स सप्तहूतो भवतु सप्तहूतो वै नामैधातं वा एतं सप्तहूतकं सन्दं सप्तहूतेत्यादक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मनित्यां त्रयिता तस्मै षष्ठकमुहूतप्रत्यक्षुणोत् षड्भूतो भवतु षड्भूतो वै नामैषः तं वा एतं षड्भूतकं सन्तं षड्ढोतेत्यादिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मनित्यां त्रयिता तस्मै पञ्चमुहूतप्रत्यक्षुणोत् स पञ्चहूतो भवतु पञ्चहूतो वै नामैषः वा एतं पञ्चहूतकं सन्तं पञ्चहूतेत्यादिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मनित्यां त्रयिता तस्मै चतुर्थकमुहूतप्रत्यक्षुणोत् सचतुर्होता भूत चतुर्होता वै नामैधातं वा एतं चतुर्होतकं सन्तं चतुर्होतेत्यादिक्षते परोक्षेण परोक्षप्रियाय वै देवाः तुमब्रवीत् त्वं वे मेने जुष्टकं हूतप्रत्यक्षरौषैः त्वयि नानाक्ष्यातार इति तस्मान्वै नागश्चतुर्होतार इत्यादिक्षते तस्मात् शुश्रूषपुत्रा नागमुर्जतमः निर्जिष्टो हृजतमः निर्जिष्टो ब्रह्मणो भवति एवं वेद इति आत्मरक्षा कर्तव्या शिवसङ्कल्पकं हृदयाय नमः एनेदं भूतं भुवनं भविष्यत्परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते तहोदातन्मे मनस्य संकल्पमस्तु येन कर्माणि प्रयुञ्जति रायतो वाचा मनसाचार्यन्ति यत्संवितं मनः सञ्चरन्ति प्राणिरस्तं मे मनस्य संकल्पमस्तु येन कर्माणि जपसा मनीषिणो यज्ञे कुण्वन्ति विदतेषु धीराः यतपूर्वं यक्षमन्तं प्रजानां तन्मे मनः शिवसंकल्पमस्तु यत्प्रज्ञानमुदचेतो दुतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नहते किञ्चन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु शुशारगरस्मानि वयं मनुष्यान्मे निर्दे पृथिविर्भाजिनीवान् पुत्रविष्टं यदचरञ्जविष्टं तन्मे मनः शिवसंकल्पमस्तु यत्नुजस्तामयजोगुं ह्रियत्वदिष्टारचनाभा विभाराः यस्मिद्दुश्चित्तं सर्वमोदं प्रजानां तन्मे मनः शिवसंकल्पमस्तु यत्तथत्वं दिशतं सुवीर्यं यज्ञस्य गुक्ष्यमनमनावमायं दशमञ्चत्रिंशदुत्तरं तन्मे मनः शिवसंकल्पमस्तु यज्जाकृतो दूरमुपैत सर्वं तत्सुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येनेदं विश्वं जगतो बभुव ये देवा महतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तु चन्द्रमास्तन्मे मनः शिवसंकल्पमस्तु येन पृथिवी
चान्तरिक्षं च ये पर्वता प्रचोदिश्चातेनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्यपसङ्कल्पमस्तु ये मनोहृदयं ये देवाये दिव्या आपो ये सूर्य रश्मिविहिते स्तोत्रे चक्षुषी सञ्चरं तन्मे मनस्यपसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं चेत् सूक्ष्मा सूक्ष्मतरञ्जयं तन्मे मनस्यपसङ्कल्पमस्तु एका च दशरथं च सहस्रं च इदं च नीतं च प्रेतं च अद्भुतं च न्यर्भुतं च तन्मे मनस्यपसङ्कल्पमस्तु ये पञ्चपञ्चादशरथं सहस्रमेतं न्यर्भुतं च देयज्ञेष्टका स्थागं शरीरं तन्मे मनस्यपसङ्कल्पमस्तु वेदाहमेदं पुरुषं महान्तवादित्यपन्नं तपसः परस्तादेश्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्येतं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वामृतबिन्दुं स्थापनं जङ्गमं चौराकाशं तन्मे मनस्यपसङ्कल्पमस्तु परात्परतरं चैव तत्पराच्चैव यत्परात्परतो ज्ञेयं तन्मे मनस्यपसङ्कल्पमस्तु परात्परतो ब्रह्मा तत्परात्परतो हरिः यत्परात्परतो धीशस्तन्मे मनस्यपसङ्कल्पमस्तु या वैदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामाथर्वै च तन्मे मनस्यपसङ्कल्पमस्तु यो वै देवं महादेवं प्रेतप्रणवः शुचिः यस्सर्वे सर्ववेदेश्च तन्मे मनस्यपसङ्कल्पमस्तु प्रेतप्रणवोङ्कारं प्रणवं पुरुषोत्तमं ओङ्कारं परमात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसो सर्वेषु वेदेषु पच्यते शमीश्वरः काय निगृणाक्ष्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जिष्टन्दनेन क्षार्जाजपलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकं यजामहे सुगन्धिं पुष्यवर्धनौ उर्वारुकं वन्दनान् मुच्चोर्मुखे यमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवता तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासाय भवद्गिरिकन्यका नीलकण्ठं नेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तौत विश्वतस्पास्तं बाहुभ्यां नमति सम्पदत्रे द्यावा पृथिवी जनयं देवये कस्तन्मे मनस्यपसङ्कल्पमस्तु चतुरो वेदानधेयिता सर्वशास्त्रमयं विदुः इतिहासपुराणानां तन्मे मनस्यपसङ्कल्पमस्तु मानो महान्तवतमानोद्भकं मानवुक्षन्तवतमान उक्षितं मानवधीर्पितरं मोदमातरं प्रजामानस्तनुवो रुद्ररीरिषा तन्मे मनस्यपसङ्कल्पमस्तु मानस्तोकेतन एमान आयुषमानो घोषमानो अश्वेषदीर्घः वेदान्मानो द्रवामितोपधीर् हविष्णुं तनपसा विदेमते तन्मे मनस्यपसङ्कल्पमस्तु अर्धं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् उद्धरेदं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनस्यपसङ्कल्पमस्तु कद्रुद्राय प्रियदसे मेढुष्टमाय दव्यसे भोजे वसन्तमुखं हृदे सर्वोक्षेषु रुद्रस्तस्मै रुद्राय नमोऽस्तु तन्मे मनस्यपसङ्कल्पमस्तु प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते योमस्तन्नो त्वैगुस्यामुदयोर ईणां तन्मे मनस्यपसङ्कल्पमस्तु ब्रह्मजिज्ञानमृतमं पुरस्ताद्विषीमतस्य रुचो वेनामहतमुद्रिया उमास्य विष्टा सदश्च यो निवसस्य विवस्तन्मे मनस्यपसङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकैत्रा जाजगतो बभूव येषेश्चद्विपदच्युतपद कस्मै देवाय अभिषाभिषे तन्मे मनस्यपसङ्कल्पमस्तु यात्मदा वरदा यस्य विष्णुपाठते प्रीतं यस्य देवा यस्य छायामृतं यस्य मृत्युः कस्मै देवाय अभिषाभिषे तन्मे मनस्यपसङ्कल्पमस्तु गन्धद्वारां दुरादर्शामित्यपुष्टाङ्करीषिणी ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं तन्मे मनस्यपसङ्कल्पमस्तु यो रुद्राग्नयोऽप्सुवोषदेशु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तन्मे मनस्यपसङ्कल्पमस्तु नमकं जमकं चैव पुरुषसूक्तं च यद्विदुः महादेवेन तत्तुल्यं तन्मे मनस्यपसङ्कल्पमस्तु यैदं शुभसङ्कल्पं सदाध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्यपसङ्कल्पमस्तु शिवसङ्कल्पकं हृदयाय नमः सहस्रतीरुषा पुरुषः सहस्राक्षसहस्रपात्रभूमिन् विश्वतो वृत्वा अत्यधिक्तदशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः